परमानन्दस्तोत्रम् परमानन्दसंयुक्तं निर्विकारं निरामयं ध्यानहीना न पश्यन्ती निजदेहे व्यवस्थितम् अनन्तसुखसम्पन्नं ज्ञानामृतपयोधरम् अनन्तवीर्यसम्पन्नं दर्शनं परमात्मनः निर्विकारं निराबाधं सर्वसङ्गविवर्जितम् परमानंदसंपन्न शुद्ध चैतन्यलक्षण उत्तम स्वात्मचिता सदेहचिता च मध्यमा अधमा कामचिंता सियात्चिताधमाधमा निर्विप्पमत्त्त्पन्न ज्ञानमेवार विवेकमंजलि तम पिबंध तपस्वन सदानन्दमयम् जीवं यो जानाति स पण्डितः स देवते निजात्मानाम् परमानन्दकारणम् नलिन्याञ्च यथा नीरम् भिन्नं तिष्ठति सर्वदा अयमात्मा स्वभावेन देहे तिष्ठन्ति निर्मलः द्रव्यकर्म मलैर्मुक्तम् भावकर्म विवर्जितम् नोकर्मरहितं सिद्धं निश्चयेन चिदात्मनः आनन्दब्रह्मण निजदेहे व्यवस्थितं ध्यानहीना न पश्यन्ति जात्यन्धायव भास्करं तद्ध्यानं क्रियते भव्यैर्मनोयेन विलीयते तत्क्षणं दृश्यते शुद्धं चित्तमत्कारलक्षणम् ये ध्यानहीना मुनयप्रधाना ते दुःखहीना नियमाद्भवन्ति सम्प्राप्य शीघ्रं परमात्मतत्त्वं व्रजन्ति मोक्षं क्षणमेकमेव आनन्दरूपं परमात्मतत्त्वं समस्तसङ्कल्पविकल्पमुक्तं स्वभावलीना निवसन्ति अनित्यं जानाति योगी स्वयमेव तत्त्वं चिदानन्दमयं शुद्धं निराकारं निरामयम् अनन्तसुखसम्पन्नं सर्वसङ्घविवर्जितम् लोकमात्राप्रमाणोऽयं निश्चयेन हि संशयः व्यवहारे तनो नो मात्रा कथिता परमेश्वरै यत्क्षणं दृश्यते शुद्धं तत्क्षणं गतविभ्रमः स्वस्थचित्तः स्थिरीभूत्वा निर्विकल्पसमाधिनः स एव परमं ब्रह्म स एव जनपुङ्गवः स एव परमं तत्त्वं स एव परमो गुरुः स एव परमं ज्योतिष स एव परमं तपः स एव परमं ध्यानं स एव परमात्मनः स एव सर्वकल्याणं स एव सुखभाजनं स एव शुद्धचिद्रूपं स एव परमं शिवः स एव परमानन्दः स एव सुखदायकः सैव परचेतनंैव गुणसागरः परम अललाद संपन्नं राजद्वेष विवर्जितं सोहं तं देह मध्येषु यो जानाति स पंडितः आकार रहितं शुद्धं स्वस्वरूपे व्यवस्थितं सिद्धमष्टगुणोपेतं निर्विकारं निरंजनं तद्रश्यं निजात्मानाम् यो जानाति सहजानन्दचैतन्यं प्रकाशाय महीयसे पाषाणेषु यथा हेमं दुग्धमध्ये यथा गृहं तिलमध्ये यथा तैलं देहमध्ये तथा शिवः काष्ठमध्ये यथा शक्तिरूपेण तिष्ठति अयमात्मा शरीरेषु योजानाति स पण्डितः इति परमानन्दस्तोत्रम्